आज हम मकर संक्रांति पर आदित्य हृदय स्तोत्र का पाठ करेंगे। ये सूर्य भगवान के स्तोत्र पाठ है। ततो युद्ध परिशांतः समरे चिंतया स्थितम् रावणं जागृतो दृष्ट्वा युद्धाय समुपास्थितम् दैवतेश्यः समागम्यः दुष्टं भयगतोरणम् उपगम्य ब्रवीदः रामगस्तस्यो भगवत इस्तदा। राम राम महाबाहो श्रीनु गृहगुहतं सनातनं येन सर्वारीन वत्सः समरे विजयिष्यसे। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावाहं जापं नित्यं क्षयं परं शिवं सर्वमंगलमांगल्ये सर्वपापप्रणाशनं चिंताशोकप्रशानमयावर्धनं मुक्तमं रश्मिमान्तं समुदन्तं देवसुरमनस्कृतं पूजयस्वः विवस्वतनं भास्करं भुवनेश्वरम् सर्वदेवात्मको होषः तेजस्वीरश्मिभावनः एषः देवसुरगणालोकानः पतिगम्भ स्थिभिः एषा ब्रह्मच विष्णुश्च शिवः स्कन्द प्रजापति महेन्द्रो धनदः कालो यमः सोमो हापापतिः पित्रो वस्वः साध्यः अश्विनो मारुतो मनुः वायुवर्हिनः प्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सवितः सूर्यः खगः पूषः गभस्तिमिना सुवर्णसादृशो भानुहिरणरेतः दिवाकरः हरिदश्वः सहस्रार्चि सप्तसप्तिमरीचमानः तिम्रो मन्थनः शम्भुस्त्वष्टः मार्तण्डको अशुमानः हिरण्गर्भः शिशिरस्तपनो अहङ्कारो रविः अग्निगर्भो आदिते पुत्रः शङ्कः शिरानाशनः व्योनामथः स्थमो भेदि ऋगयजुसमापरागः धनुवृष्टिरापं मित्रो विन्ध्यावीथिपल्लवमगम् आतपीमण्डलीमृत्युपिङ्गलः सर्वतापनः कविविश्वो महातेजः रक्तसर्वभवोद्भवः नक्षत्रग्रहा राणमाधपो विश्वभावनः तेजस्मापिह तेजस्विह द्वादशात्मनः नमोऽस्तु ते नमः पूर्णाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानामपत्ये दिनाधिपत्ये नमः जयाय जयभद्राय हर्यश्रवण नमो नमः नमो नमः सहस्रासो आदित्या नमो नमः नाम उग्राय वीराय सारगाय नमो नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशान्यच्युत्यासाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघनाय हिमघनाय शत्रुघ्नामित्यात्मने कृतघ्नाय देवाय ज्योतिषामपत्ये नमः तपत्तश्यामिकारभाय हरये विश्वकर्मणे नमस्तो अभिन्नाय रुचये लोकसाक्षिणे नाशयत्येषः वैभूतं तमेश सृजनी प्रभु पायत्येषः
तपतेशः वर्षयतेशः गभस्थिभिः। एषः सुप्तेषु जागृति भूतेषु परिनिष्ठः। एषः च वाग्निहोत्रं च फलं चैव अग्निहोत्रिणां देवस्य कृतवस्येव क्रतूणां फलमेव च। यानि कृत्याणि लोकेषु सर्वेषु परमं प्रभु एनमापुत्सह कृच्छेषु कांतरेषु भयेषु च। कीर्तयानः पुरुषः काशीनावसीदति राघवः। पूजस्येवन्माकाग्रो देवदेवं जगत्तितम्। एतत्त्रिगुणात्मकं जपत्वा युद्धेषु विजयस्यसिह। आस्मिनः क्षणे महाबाहो रावणं त्वं जहिष्यसिह। एवमुक्तः ततो अगस्त्यो जगं या यथागतम्। एतत् श्रुत्वा महातेजः नष्टशोक अभवतः। तदः धारयामासः सुप्रीतो राघवः प्रयात्मवानः। आदित्यं प्रेच्छायः जपत् वेदं परं हर्षमाप्नुवान्। चीरचम्यः शुचीभृत्वा धनुरादायः वीर्यवानः। रावणं प्रेच्छया हष्टात्मकः जयार्थः समुपागतम्। सर्वयत्नेन महाताः वृतस्यास्य वधे अभवतः। अथ रविरवद निरीक्षयः रामं मोदितामना परं हर्ष्यमाणः निशीचरपति साक्षयं विदित्वः। सुरगणामध्यगतो वचः सत्वरेति। तो ये आदित्य हृदय स्तोत्र संपूर्ण हुआ। बोलो आदित्य भगवान की जय।